ఓం శ్రీ పరమాత్మనే నమః. 23వ దశకము. ఛందస్సు వసంత తిలక. ప్రాచేతసస్తు భగవన్యపరో హి దక్షః త్వత్సేవనం వ్యధిత సర్గ వివృద్ధి కామః ఆవిర్బభూవిథ తదాలసదష్టబాహుః తస్మై వరం దది తథాం చ వధూమసిగ్నీం తస్యాత్మజాస్త్వయుతమీశ పునః సహస్రం శ్రీనారదస్య వచసా తవ మార్గమాపుః నైకత్ర వాసమృషయే సముమోచ శాపం భక్తోత్తమస్తృషిరనుగ్రహమేవ మేనే షష్ట్యా తతో ద్రుహితృభిः సృజతః కులౌఘాన్ దౌహిత్రసూనురథ తస్య స విశ్వరూపः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्सूरसेनविषये किल चित्रकेतुः पुत्रग्रहीनुपतिरङ्गिरसः प्रभावात् लद्वैकपुत्रमथ तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नुपतिं न युङ्क्ता स्तोत्रं च मन्त्रमपि नारदोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहर्षशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रनुन्नो दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि वर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचारा अत्यन्तसङ्गविलयाय भवत्प्रनुन्नो नूनं सरूप्य गिरिमाप्यमहत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मायाभिषेवे निःसम्भ्रमस्त्वमययाचितशापमोक्षो पुत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते तत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरितोऽभिलेभे दृष्टा स एऽपि शुभदैव भवन्निषेवा तत्रादृशत्वमवमां पवनालयेश श्रीहरये नमः।